मैं प्रस्तुत करने वाला हूँ। श्री गणेश अथर्व शिष्य। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतो मां वक्तारं श्रोतारं दातारं दातारं अवानुप्राणवशिष्य अवपश्चात् पुरस्तात् उत्तरात् दक्षिणात् चोदरात् दरात् सर्वतोमां पाहि पाहि समन्तात् त्वं वाङ्मयं चिन्मयं आनन्दमयं ब्रह्मणं त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगितं तत्तो जायते सर्वं जगितं तत्तो सृष्टिति सर्वं जगितं त्वया नष्टि सर्वं जगितं त्वया प्रतीति त्वं भूमिरापो नलो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतं त्वं देवत्रयातीतं त्वं कालत्रयातीतं त्वं मूलाधारस्थितोषनित्यं त्वं शक्तित्रयमुखं त्वं योगिनोदयन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुरं गणाधिं पूर्णमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारपत्तरहृदेन्दुविशुद्धं तारेण लिखितम् एतत्त्वमनुस्वरूपं लकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशन्तरूपं बिम्बरुत्तररूपं माधवसन्तानः सहिता सन्धिः सैषा गणेश विद्या गणकिशेः निश्चित गायत्री छन्दः गणपति देवता ओम गण गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं वेदं च वरदं हस्ते निद्राणं विंशोद्भुजं रक्तं लम्बोदरं शूलपकर्णकं रक्तवाहिकं रक्तगमनानिलिप्नाङ्गं रक्तपुष्पे सुपूजितं भक्तानि कम्पिनं देवं जत्कारमुच्युतम् आविर्भूतं देशस्यातो प्रकृतेः पुरुषात्तरम् एवं दायन्ति नियमनित्यस्य योगी योगिनोरः नमो बृहस्पतये नमो गणपते नमो ब्रह्मस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवस्ताय शिवैकमूर्ते नमो नमः। थैंक यू। वाह।